नमो नमः अयि सुरसरस्वती समाराधन तत्पराः समायान्तु अद्य वयम् सकल विद्या जगति लब्ध प्रतिष्ठस्य विश्वस्मिन् विद्यमानेषु सर्वेषु संस्कृत विश्वविद्यालयेषु अग्रगण्यस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य जयपुर परिसरस्य परिचयं प्राप्नुमः। अस्ति अस्यां वसुंधरायां पुण्यभूमौ भारतवर्षे लोकहिताय समर्पितचित्तानां मातृभूमये समर्पितप्राणानां त्यागधनानां धीराणां वीरवराणां तपस्थानं राजस्थानं नाम राज्यम्। अस्य राजस्थानप्रदेशस्य मोतीडूंगरी गणेशाधिष्ठितायां श्री गोविंद देव पुण्यनाम संकीर्तन पूतायां हवामहल अल्बर्ट हॉल संग्रहालय वेधशाला सिटी पैलेस आमेर दुर्ग प्रभृति पर्यटनस्थलैः सुशोभितायां अपरा काशी इति नामना प्रसिद्धायां पाटल वर्ण विभूषितायां राजधान्यां जयपुरे केंद्रीय संस्कृत विश्वविद्यालयस्य जयपुर परिसरो विराजते। अस्य विश्वविद्यालयस्य त्रयोदश परिसराः भारतस्य विविधस्थानेषु विद्यन्ते, येषु न केवलं ज्ञानविज्ञानयोः पारंपरिकशास्त्राणाम् अपितु संगणकादि आधुनिक विषयाणाम् अपि उत्कृष्टं अध्ययनं अनुसंधानं च प्रचलति। एतेषु परिसरेषु एषः जयपुर परिसरः अन्यतमः। योनूचानः सनो महानिति विश्वविद्यालयस्य ध्येयवाक्यं स्मरन्तो वयं यदा परिसरस्य मुख्यद्वारेण रम्यं प्रासादं प्रविशामः तदा अस्माकं नयनयोः पुरतः समायाति परिसरस्य कीर्तिरिव सर्वशुक्ला सरस्वती। परिसरेस्मिन् निदेशकपदे पदस्थाः सन्ति शिक्षाशास्त्रविचक्षणाः आचार्याः सुदेशकुमारशर्ममहोदयाः। संस्कृतायोगस्य अनुशंसया संस्कृतभाषायाः संरक्षणाय भारतीयशास्त्राणाम् अध्यापनाय च शिक्षामन्त्रालयस्य आश्रयेण सप्तत्युत्तरनवदशतमे वर्षे राष्ट्रियसंस्कृतसंस्थानस्य स्थापनम् अभवत्। देशेऽस्मिन् भारतसर्वकारस्य संस्कृतनीतीनां योजनानां च कार्यान्वयनाय नोडल एजेंसी इति रूपेण कार्यं कर्तुम् इदं राष्ट्रियसंस्कृतसंस्थानं द्व्युत्तरद्विसहस्रतमे वर्षे मानितविश्वविद्यालयस्य स्थानम् अवाप्नोत्। विंशत्युत्तरद्विसहस्रतमवर्षस्य मार्च मासे भारतस्य संसदः अधिनियमेन राष्ट्रियसंस्कृतसंस्थानं केन्द्रीयविश्वविद्यालयरूपेण परिणतम् अभवत् इति सर्वेषां कृते हर्षस्य अवसरः। विश्वविद्यालयस्य अस्य देशे प्रसृतेषु द्वादशसु परिसरेषु जयपुर परिसरः लघु भारतमिव अन्यतमो विद्यते। अस्मिन् परिसरे नवविद्याशाखाः विलसन्ति यत्र आधुनिकशिक्षायाः पारम्परिकशास्त्राणां च अध्यापनं पारङ्गताः शिक्षकाः कारयन्ति। आधुनिकविषयान् अतिरिच्य शिक्षाशास्त्रसहितानां सर्वेषां विषयाणाम् अध्ययनस्य माध्यमः परीक्षालेखनस्य माध्यमश्च केवलं संस्कृतमेव भवति। पारम्परिकविषयाणां पाठ्यक्रमोऽपि सरलमानकसंस्कृतेन सह सङ्गतो वर्तते। वाईफाई सक्षमोऽयं परिसरः। परिसरेऽस्मिन् नेट GRF CTET इत्यादीनां प्रतियोगितापरीक्षाणां सिद्धतायै छात्रेभ्यः अनूचानशिक्षणकेन्द्रमिति विशेषकेन्द्रं सञ्चाल्यते। किञ्च अत्र अत्यल्पशुल्केन महिलापुरुषयोः कृते
छात्रावासस्य सौविध्यमपि वर्तते। प्राशासनिक क्षेत्रेषु अपि पूर्व छात्राः कार्यरताः सन्ति। देशस्य विविध प्रान्तेभ्यः तत्रापि विशेषतः पंजाब, हरियाणा, उत्तराखंड, गुजरात, ओडिशा, आंध्र प्रदेश प्रभृतिभ्यः विविधेभ्यः प्रान्तेभ्यः अत्र छात्राः पठितुं समायान्ति। महान् प्रमोदः यत् परिसरोयं भौतिक संसाधन दृष्ट्यापि प्रवर्तमानः वर्तते। सद्यः एव अयं परिसरः नवनिर्मिते बहुउद्देशीय भवने पदार्पणं करिष्यते। तेन इतोपि शैक्षिक गुणोत्कर्षस्य संभावनाः परिलक्षिताः भवन्ति। रक्षार्थं वेदानामस्ति यत्र विविध यज्ञपात्राद्युपेता वेदविद्याशाखा, यत्र वटवः पारंपरिकरीत्या वेदाध्ययनं कुर्वन्ति। षट्सु वेदांगेषु प्रधानं व्याकरणं पठितुं व्याकरणशास्त्रविद्याशाखा। एषा विद्याशाखा छात्रसंख्यादृष्ट्या, शिक्षणगुणवत्तादृष्ट्या च अग्रगण्या वर्तते। त्रिस्कन्धं ज्योतिषं पठितुं ज्योतिषशास्त्रविद्याशाखा अत्र वर्तते। अत्र छात्राः सिद्धान्तग्रन्थैः समं विविधखगोलयन्त्रैः ज्योतिषशास्त्रस्य सैद्धान्तिकं प्रायोगिकञ्च ज्ञानं लभन्ते। धर्मस्य तत्त्वं विज्ञातुम् अत्र धर्मशास्त्रविद्याशाखा अस्ति। अस्यां विभिन्नस्मृतिग्रन्थानाम् अनुशीलनेन छात्राः धर्मेण समं भारतीयां संस्कृतिमपि जानन्ति। सर्वेभ्यो नमः। मम नाम ज्ञानसिन्धुः अस्ति। अहम केन्द्रीय संस्कृत विश्वविद्यालयस्य जयपुर परिसरस्य साहित्य विद्याशाखायाम् आचार्य द्वितीय वर्षे पठामि। अत्र आचार्याः शिक्षकाश्च स्वविषयस्य विशेषज्ञाः सन्ति। ते प्रतिदिनं यथासमयं पाठयन्ति, एवं तेषां पाठनरीति अतीव समीचीना वर्तते। ते पाठनसमये कदाचित् स्वानुभवम् उक्त्वा अस्मान् छात्रान् व्यवहारिक ज्ञानमपि ददति। पुनश्च संस्थानस्य समयं विहाय यदा छात्रस्य शंका अस्ति चेत् तस्य शंकायाः समाधानेऽपि ते आनन्दम् अनुभवन्ति। एतादृशाः अस्माकम् आचार्याः सन्ति। पुनश्च ये अस्माकम् अग्रजाः सन्ति, ते वस्तुतः अग्रजाः सन्ति, ते ज्येष्ठत्वस्य वपुंसि सन्ति। ते सर्वदा अस्मान् अनुजान् पाठयन्ति। एवं यदि कोऽपि अनुजः किमपि नूतनं जानाति, तदानीं तस्मात् अनुजादपि पठने ते संकोचं न अनुभवन्ति। साकल्येन अथवा साररूपेण वक्तुं शक्यते यत् बोधयन् निर्गुणं ब्रह्म, सगुणोऽयं परिसरः, विद्वत् विद्यार्थिरत्नानाम् आकरोऽयं परिसरः। नमो नमः। परिसरस्य संस्कृतसाहित्यविद्याशाखायां रसशास्त्रविचक्षणाः लब्धप्रतिष्ठाः आचार्याः विनयान् काव्यशास्त्रं काव्यञ्च पाठयन्ति। भगवतो महावीरस्य आचारपूतं दर्शनं पठितुमत्र जैनदर्शनविद्याशाखा अपि विद्यते। परिसरस्य दर्शनविद्याशाखायां सर्वेषां भारतीयदर्शनप्रस्थानानाम् अध्ययनम् अनुसन्धानञ्च प्रवर्तते। परिसरस्य आधुनिकविद्याशाखायां शास्त्रीस्तरे हिन्दीभाषा, हिन्दीसाहित्यम्, आङ्ग्लभाषा, आङ्ग्लसाहित्यं, राजनीतिविज्ञानं, सङ्गणकविज्ञानं,
इत्यादि विषयान् बोधयितुं कुशल प्राध्यापकाः विराजन्ते। शिक्षाशास्त्री शिक्षाचार्य कक्षासु निपुण शिक्षकाणां निर्माणाय शिक्षक प्रशिक्षणाय अत्रत्या शिक्षाशास्त्र विद्याशाखा लब्ध प्रतिष्ठिता अस्ति। अस्यां विद्याशाखायां देशस्य विविध प्रान्तेभ्यः छात्राः पठितुं समायान्ति। वस्तुतः परिसरोयं योगी इव प्रज्ञानं प्रकल्पयति। यदुक्तं योगसूत्र व्यासभाष्ये आगमेनानुमानेन ध्यानाभ्यासबलेन च त्रिधा प्रकल्पयन् प्रज्ञां लभते योगमुत्तमम्। परिसरेस्मिन् योगविषये प्रमाणपत्र पाठ्यक्रमोऽपि सञ्चाल्यते। अत्रत्यछात्राः स्वाध्यायेन समं योगेनापि व्यक्तित्वविकासं साधयन्ति। स्वाध्यायात् योगमासीत योगात् स्वाध्यायमामनेत् स्वाध्याय योगसंपत्त्या परमात्मा प्रकाशते। वंदे संस्कृत मातरम् सर्वेभ्यो नमः। राष्ट्रीय संस्कृत संस्थानम् इति प्रसिद्धस्य अस्य विश्वविद्यालयस्य अहम् व्याख्यात्र रूपेण 70वें वर्षे प्रवेशं लब्धवान्। तस्य दशक चतुष्टयम् इदानीं जायमानमस्ति। चतुर्थे दशके अहम् अस्मि। एष परिसरः दैनन्दिनं नित्यं प्रवर्धमानः विकासशीलः परिदृश्यते। एतस्य परिसरस्य गौरवं महदस्ति। अत्रत्य छात्राः अत्यन्तं विनीताः, स्वाध्यायपरायणाः, अध्ययनशीलाः, क्रीडापटवः, अभिनयकुशलाः सन्ति। एषः परिसरः विद्वद्भिः परिपूर्णः अस्ति। परिसरे विद्यमानाः विद्वांसः, शास्त्रज्ञाः, कर्मकुशलाः, कर्मठाः अत्यन्तं सौहार्द्रभावेन व्यवहरन्तः, छात्रान् प्रेरयन्तः, अस्य परिसरस्य प्रतिष्ठायै अहर्निशं सेवमानाः परिदृश्यन्ते। तेषु बहवः युवानः विद्वांसः सन्ति। यूनां विदुषां च सहयोगेन एष परिसरः नित्यं प्रवर्धमानः, विवर्धमानः परिदृश्यते। एतस्य परिसरस्य सदस्यः भूत्वा अहं व्याख्यातृरूपेण आचार्यरूपेण अहम् आनन्दम् अनुभवामि। संस्कृतस्य सेवायै अहर्निशं सेवा करणीया इति काचित् दृढा मतिः भवति। अत्रत्य छात्रान् दर्शं मम अत्यन्तम् उत्साहः भवति। अनेन उत्साहेन एव अस्य परिसरस्य प्रगत्यर्थं ममत्वभावनया कार्यं करणीयमिति मामकीनः सङ्कल्पः अस्ति। तेन सङ्कल्पेन अहम् अग्रे सरामि। सर्वेषामपि छात्राणाम्, अध्यापकबन्धूनां, कर्मचारिणां च सर्वेषां सहयोगेन, निदेशकस्य कुशलनेतृत्वे, अस्माकं मान्यकुलपतीनां मार्गदर्शने, अस्माकं मान्यकुलपतीनां सुचिन्तने, सुदीर्घचिन्तने, भाविचिन्तने च अयं विश्वविद्यालयः अत्यन्तं कीर्तिशिखरं प्राप्स्यति इत्यत्र नास्ति सन्देहः। जयतु संस्कृतं, जयतु भारतम्। विविधशास्त्रशाखिनः भारतीयज्ञानद्रुमस्य एधमाना पल्लवा इव परिसरस्य शोधच्छात्राः विकसन्ति। अहं मनीषा आर्या। अहं साहित्यविभागे गीतगोविन्दस्य नारायणी टीकां स्वीकृत्य शोधरता अस्मि। मम शोधकार्यं प्रायः जातम्। अधुना मम अन्तिमः वर्षः प्रचलति। मम नाम सत्यव्रत मिश्रा अस्ति। अहं जयपुर वास्तव्यः अस्मि। इदानीं च व्याकरण विषयम् अवलम्ब्य प्रथम वर्षे शोधकार्ये प्रविष्टः अस्मि। छात्राणां स्वाध्यायार्थम् अत्र विद्यावाचस्पति मधुसूदन ओझा नाम्ना समृद्धः पुस्तकालयोऽस्ति। परिसरस्य ग्रन्थालयः ई ग्रन्थालय प्रबन्धन प्रणाल्याः क्लाउड 4.0 इति आवृत्त्या संयुक्तो सन् ओपेक इति तन्त्रांशमाध्यमेन कैटलॉग अन्वेषणे उपयोक्तॄणां कृते मुक्तावसरं प्रददाति।
अत्र विद्यमानाः दुर्लभग्रन्थाः अनुसन्धानकर्तॄणाम् उपकाराय कल्पन्ते। परिसरे अध्ययनं कुर्वतां विद्यार्थिनां, शोधार्थिनां, शिक्षकानां च अध्ययनार्थम् अत्र सर्वविधं सौविध्यं विद्यते। भारतीयज्ञानपरम्परायां संहितानां सिद्धान्तानां अनुसन्धानाय प्रकाशनाय च परिसरोऽयं प्रतिवर्षं जयन्ती इति शोधपत्रिकायाः प्रकाशनमपि करोति। नमस्ते, मैं अभिषेक कुमार शर्मा की माँ, केंद्रीय संस्कृत विश्वविद्यालय जयपुर परिषद और यहाँ के सभी गुरुजनों को प्रणाम करती हूँ, क्योंकि इस परिसर ने मेरे बेटे को संस्कृत जगत में बहुत अच्छी पहचान दी है और इसी परिसर से मेरे बेटे ने साहित्य विषय में शास्त्री, आचार्य और PhD की है और इसी दौरान परिसर और सहयोग के गुरु जी के सहयोग से मेरे बेटे ने अखिल भारतीय स्पर्धा स्तर पर स्वर्ण पदक भी जीता है और गुरुजी और परिसर के सहयोग से ही एक ही बार में NET JRF भी प्राप्त किया है और गौरव का क्षण हमारे लिए ये रहा कि हमारे बेटे का केंद्रीय संस्कृत विश्वविद्यालय जयपुर परिसर में ही अध्यापक के रूप में चयन हुआ है। इसके लिए इसका कारण गुरुजी और परिसर का कि छात्रों के साथ अच्छा व्यवहार, अच्छा वातावरण करना, रहना ठीक से, यह बच्चों के तरक्की का कारण है और बच्चे बहुत अच्छे से तरक्की कर रहे हैं गुरुजी और परिसर के कारण ही और आगे करते भी रहेंगे। जो कि इस परिसर ने मेरे बेटे को दिया है, इसके लिए मैं इस परिसर और यहाँ के सभी गुरुजनों की सदा ही ऋणी रहूँगी। धन्यवाद। संस्कृतज्ञाः स्वभावेन प्रयोगशरणाः भवन्ति, आपरितोषाद् विदुषां न साधुमन्ये प्रयोगविज्ञानम् इति कालिदासीयप्रयोगनिकषे अयं परिसरः आत्मानं निरन्तरं परीक्षते। विविधपारम्परिकशास्त्राणाम् आधुनिकविषयाणां च प्रायोगिकज्ञानसम्पादनाय अस्मिन् परिसरे ज्योतिषप्रयोगशाला, सङ्गणकप्रयोगशाला, सूचना सम्प्रेषणप्रविधिप्रयोगशाला, भाषाप्रयोगशाला, मनोविज्ञानप्रयोगशाला इत्येवं विधाः बहव्यः प्रयोगशालाः अत्र विद्यन्ते। शरीरमाद्यं खलु धर्मसाधनम् इत्युक्तिम् आत्मसात् कृतवतां छात्राणां भौतिकसौष्ठवसम्प्राप्तये अत्याधुनिकैः यन्त्रैः समन्विता व्यायामशाला अपि परिसरे विनिर्मिता अस्ति। अत्रत्यछात्राः नाट्यप्रयोगसंविधाने दक्षाः नटा इव मञ्चेषु अभिनेयार्थम् उपस्थापयन्ति। युवमहोत्सवेषु नृत्यगीतादिषु राजस्थानस्य लोकपरम्परापूरितैः नृत्यगीतवाद्यैः सभ्यान् तोषयन्ति। परिसरस्यास्य छात्राः न केवलं स्वीयं प्रातिभं वितन्वते प्रत्युत स्वसामाजिकदायित्वमपि सम्यक् परिपालयन्ति। रक्तदानं वा भवतु, स्वच्छताकार्यं वा भवतु, परिसरच्छात्राः सर्वदा बद्धपरिकराः भवन्ति। परिसरेस्मिन् अध्ययनं कुर्वतां छात्राणाम् आवासव्यवस्था दृष्ट्या मण्डनमिश्र पुरुषच्छात्रावासः, महिलाछात्रावासश्च विद्यते। परिसरस्यास्य विकासानुगुणम् अत्र बहुद्देशीयभवनम् अपि। मम नाम यशस्वी गोस्वामी, अहं प्राक्शास्त्री प्रथमवर्षे अस्मि। इदं मम प्रथमवर्षम् अस्ति। अस्मिन्नेव वर्षे अहं विविधकार्यक्रमेषु बहून् अवसरान् प्राप्तवती। विश्वविद्यालयम् आगत्य अध्ययने अन्यासु क्रियासु च अहं बहु किमपि शिक्षितवती। अहं नेहा राजपुरोहितः, साहित्यविद्याशाखायाः छात्रः अस्मि। सार्धचतुर्वर्षेभ्यः
साहित्य विद्या शाखायां वर्ते। पूर्वमपि मया संस्कृतम् अधीतं, परम् अत्र आगत्य शास्त्रज्ञाने प्रवेशः प्राप्तः। भाषाज्ञानं तु सरलं वर्तते, परं शास्त्रज्ञानम् एव अस्माकं जीवनं सफलीकरोति, सत्यमार्गं च प्रदर्शयति इति मम अनुभवः। नमो नमः, मम नाम सुकेता अस्ति। अहम् अत्र केन्द्रीय संस्कृत विश्वविद्यालयस्य जयपुर परिसरस्य साहित्य विभागे आचार्य द्वितीय वर्षे पठामि। अत्र गुरवः अतीव सरलाः सन्ति, ते विषयस्य ज्ञानं तु ददति एव, सहैव व्यावहारिक ज्ञानम् अपि ददति। अत्रत्य वातावरणं बहु सम्यक् अस्ति, पठनस्य वातावरणं प्राप्य वयं सम्यक् रूपेण अत्र पठनं कुर्मः। शास्त्रधारकं भवतु भारतम्। भारतं भवतु भारतम्। कर्म धर्म नैष्ठिकं भवतु भारतम्। इत्थं केन्द्रीय संस्कृत विश्वविद्यालयस्य जयपुर परिसरः न केवलं राजस्थाने अपितु संपूर्ण भारते संस्कृतस्य प्रचाराय शास्त्राणां संरक्षणाय च बद्धपरिकरो विराजते तराम्।